ततशाखान्तरे लीनं दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रं तं विद्युत्सङ्घातपिङ्गलम् साधुदर्शकं तत्र प्रसृतं प्रियवादिनम् उल्लासोपोत्तराभासं दत्तजामीकरेक्षणम् मैथिली चिन्तयामास विस्मयं परमं गता अहो भीममिदं रूपं वानरस्य दुरासुरम् दुर्निरीक्षमिति ज्ञात्वा पुनरेव मुमोहसा विललापवृतं सीताकरुणं भयमोहिता राम रामीति दुःखार्ता लक्ष्मणेति जभामिनी रुरोध बहुधा सीता मन्दं मन्दस्वरासुति सातं दृष्ट्वा हरिश्रेष्ठं विनीतवदुपस्थितम् मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी सा वीक्षमाणा प्रियभुग्नभक्त्रम् शाखामृगेन्द्रस्येधोक्तकारम् गदरिषपिङ्गाधिपतेरमात्यम् वातात्मजम् बुद्धिमताम् वरिष्ठम् सातं समीक्ष्यैव हृदम् विसंज्ञा यथासु कल्पेव बुभूव सीता चिरेण संज्ञाम् प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा स्वप्ने मयायम् विहृतोऽद्य दृष्टशाखामृगशास्त्रगणैर्निषिद्धः स्वस्त्यस्तु रामाय सलक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः स्वप्नोऽपि नायम् न हि मेऽस्ति निद्रा शोकेन दुःखेन च पीडितायाः सुखं हि मे नास्ति यतोऽस्मि हीना तेनेन्दुपूर्णप्रतिमाननेन रामीति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवती तमेव तस्यानुरूपान् च कथाम् तमर्धम् एवम् प्रपश्यामि तथा शृणोमि अहम् हि तस्याद्य मनोभवेन सम्पीडिता दद्यतु सर्वभावा विचिन्तयन्ती सततम् तमेव तथैव पश्यामि तथा शृणोमि मनोरथस्यायति चिन्तयामि तथापि बुद्ध्या च वितर्कयामि कीकारणम् तस्य विनास्ति रूपम् सुव्यक्तरूपस्य वदत्ययम् माम् नमोऽस्तु वाचस्पतये सवज्रिणी स्वयम्भुवे चैव हुताशनाय च अनेन चोक्तम् यदिदम् ममाग्रतो मनोकसातच्च तथास्तु नान्यथा इत्यार्थे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 32 सर्गः आपदामुपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः दासोऽहम् कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानाम् निहन्ता मारुतात्मजः न रावणसहस्रम् मे युद्धे प्रतिफलम् भवेत् शिलाभिस्तु प्रहरतः पादपैस्तु सहस्रशः अर्धयित्वा पुरीम् लङ्कामभिवाद्यमैथिलीम् समृद्धार्धे गमिष्यामि निशताम् सर्वरक्षसाम् श्रीरामाय नमः।